ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चनवतितमः पाठः गतपाठः प्रवृत्तः। अस्मिन् पञ्चनवतितमे पाठे वयं कमुधातुसम्बद्धान् विशेषान् पठितवन्तः। तत्र आदौ तावत् कामयते इति लटि रूपम् अस्माभिः साधितं। कं धातोः णिङन्तम् इदं रूपं कमेर्णिङ् इत्यनेन णिङ् तत्र स्वार्थे प्रत्ययः भवति इति। कामि नाम उपधावृद्धौ संज्ञां कामि इति धातोः कामयते कामयेते कामयन्ते इत्यादीनि रूपाणि लटि साधितानि। ततः अयामन्ताल्वा यत्नविष्णुषु इति तत्र सूत्रम् अस्माभिः पठितं। तस्य अर्थः दृष्टः। आम् अन्त आलु आय इत्नु इष्णु एषु णेः अयादेशः स्यात् इति। वक्ष्यमाणलोपापवादः इति नाम णेरणिटि इत्यस्य अपवादः अयं भवति। अतः प्रकृते कामि इति इ इत्यस्य स्थाने अय इति आदेशे सति कामयाञ्चक्रे कामयाञ्चक्रात् इत्यादीनि उदाहरणानि साधितानि। ततः आयादय आर्धधातुके वा इति। आर्धधातुके लकारे परे अयम् आयादिषु अन्तर्भवति णिङ् इति कृत्वा यस्मिन् पक्षे आर्धधातुके परतः अस्य विधानं न भवति तस्मिन् पक्षे चकमे इति इत्यादीनि चकमे चकमाते चकमिरे इत्यादीनि रूपाणि लिटि दृष्टानि। तदनन्तरं कामयिता कमिता कामयिष्यते कमिष्यते इत्यादीन्यपि दृष्टानि। लुङि तु कश्चन विशेषः तत्र दृष्टः। ण्श्रिदुसृविः कर्तरिच्चङ् इति तस्य अर्थः दृष्टः। ण्यन्तात् शयादिभ्यश्च श्लेश्चङ् स्यात् कर्तृर्थे लुङि परे इति। अतः तत्र अकाम् इ अत इत्यस्याम् अवस्थायां तत्र णेः लोपार्थं सूत्रमारब्धं। णेरनिटि अनिडादौ आर्धधातुके परे णेर्लोपः स्यात् इति तस्य अर्थः दृष्टः। तत्र उक्तं परत्वात् एरनेकाचः इति णि प्राप्ते। ण्यल्लोपौ इयं ञणगुणवृद्धिः दीर्घेभ्यः पूर्वप्रतिषेधेन इति वार्तिकं तत्र आरब्धम्। तत्र उक्तं णिलोपस्य तु पाचयतेः पाक्तिः इत्यादिः क्तिजन्तम् अवकाशः इति भावः। अतः नाम निरवकाशत्वं णिलोपस्य न भवति णेरणिट् इत्यस्य न भवति इति कृत्वा प्रकृते नाम एतद्वार्तिकम् अपेक्षितमेव। तदनन्तरम् अनिटि इति ग्रहणसामर्थ्यात् तस्य वार्तिकस्य वैयर्थ्यमपि प्रतिपादितम्। इदमुक्त्वा यत् वस्तुतस्तु अनिटि इति वचनसामर्थ्यात् आर्धधातुकमात्रस्य अयं विषयः भवति। तथा च इङादेः अपवादः एव अयं भवति इति। तर्हि तत्र अततक्षत् इत्यत्र इयङं प्रबाध्य कथं णेर्लोपः प्रवर्तते। इयङं प्रबाध्य णेर्लोप प्रवृत्तेः उदाहरणं तत्र अततक्षत् इति अस्माभिः दृष्टं। तदनन्तरं यणं प्रबाध्य णेर्लोपः प्रवर्तते यस्मिन् उदाहरणे तत्र आडिटत् इति उदाहरणं दृष्टं। पुनश्च गुणं प्रबाध्य णेर्लोपः प्रवर्तते इत्येतदर्थं कारण इति उदाहरणं दृष्टं। पुनः वृद्धिं प्रबाध्य णेर्लोपः प्रवर्तते इत्यत्र कारकः इत्युदाहरणं दृष्टं। किञ्च दीर्घं प्रबाध्य णेर्लोपः एव प्रवर्तते इति इत्यत्र कार्यते इति च रूपम् अस्माभिः तत्र दृष्टं। सम्यक्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। वृद्धिरिति उदाहरणसूचनमिदं कारक इति कृञधातोर्ण्यन्तात् कर्तरि ण्यन्तात् कारि इत्यस्मान्नुलि अकादेशे वृद्धिं बाधित्वा पूर्वविप्रतिषेधान्निलोपे रूपं दीर्घ इति उदाहरणसूचनं। कार्यते इति कृञधातोर्ण्यन्तात् कर्तरि इत्यस्मात् कर्मणि लटि यकि अकृत्सार्वधातुकयोः इति दीर्घं बाधित्वा पूर्वविप्रतिषेधान्निलोपः।
तथा च प्रकृते काम् इ अ ता इत्यत्र नाम प्रकृते कम् धातोः या स्थितिः अस्माकं सविधे लब्धा वर्तते एरनेकाचः इति यणं बाधित्वाणि लोपे काम् अ ता इति स्थितम् सम्यक् काम् अ ता इत्यवस्थायां तत्र इदानीम् अग्रे अस्माभिः सूत्रं पठनीयं वर्तते इति एतावान् विषयः अस्माभिः गते पाठे पठितः अयं च 95तमः पाठः भ्वादिप्रकरणस्यास्य अस्माकं क्रमे प्रवृत्तः अधुना तावत् तत्र 96तमः पाठः अस्माकं क्रमे अत्र अग्रे आरब्धो भवति तत्रादौ सूत्रं पठनीयम् अस्ति व्याख्याता तत्र इङ्गितं करोति णौ चङि इति अपि च एतावता अस्माभिः स्थितिः प्राप्ता वर्तते नाम णिलोपं विधाय स्थितिः प्राप्ता वर्तते काम् अत इति तत्र काम् इति तदेव णिजन्तः धातुः अ इति चिलेः स्थाने विहितः चङ् अस्ति णिश्रीदुसृभ्यः कर्तृचङ् इत्यनेन त इति तु तत्र प्रत्ययः वर्तते लुङः स्थाने लादेशः विहितः वर्तते सूत्रं णौ चङ्युपधाय ह्रस्वः साप्तमिकमिदं सूत्रं वर्तते वयं जानीमः पश्यन्तः च स्मः णौ इति सप्तम्यन्तं भवति च्यङि इति अपि सप्तम्यन्तं भवति उपधायाः इति षष्ठ्यन्तं भवति किञ्च ह्रस्वः इति प्रथमान्तं भवति तत्र व्याख्याता कथयति अङ्गाधिकारादाः यदङ्गम् इति नाम अङ्गस्य इत्येतस्मिन् अधिकारे इदं पठितं भवति सूत्रं मूले सूत्रार्थः द्रष्टव्यः चङ्परेणौ एवं खलु णौ चङि इति उक्तं खलु नाम तादृशणि परतः भवेत् यस्मात् परतः चङ् अपि भवेत् चङ्परेणौ यदङ्गं भवति तस्य उपधायाः ह्रस्वः स्यात् इति खलु उच्यते वा न वा तर्हि इदानीं प्रकृते णेर्णिटि इत्यनेन अस्माभिः लोपः खलु कृतः अतः काम् अति इत्यवस्थायां तादृशः चङ् परतः नास्ति यः णेः परतः भवतु इति वक्तुं न शक्यते प्रत्ययलोपे प्रत्ययलक्षणम् इति प्रत्ययलक्षणसमाश्रयणात् सम्यक् एवं खलु अतः चङ्परेणौ यदङ्गं तस्य उपधायाः तर्हि चङ्परेणौ अङ्गं किं वर्तते काम् इति अङ्गं वर्तते एवं खलु यस्मात् प्रत्ययविधिस्तदादिप्रत्ययङ्गं तस्य ह्रस्वः अत्र भवति वा न वा अतः तत्र स्थितिः लब्धा भवति कम् अत इति ततः अग्रे किं कर्तव्यं तदग्रे वक्ष्यते ततः पूर्वं व्याख्यातः केचन विचाराः उच्यमानाः सन्ति तान् विचारान् पश्यामः कथयति उपधायाः किं नाम सूत्रे उपधायाः इति कुतः उच्यते कथयति अचकाङ्क्षत् इति अचकाङ्क्ष इत्यत्र काङ्क्ष इति भवति खलु तत्र नाम चङ्परे णौ परतः नाम चङि परे णिच् परतः भवति अङ्गात् परन्तु अत्र यः उपधाभूतः वर्णः वर्तते सः कः काङ्क्ष एवं खलु सः ककारः खलु वर्तते तस्य च ह्रस्वः न भवति ह्रस्वः कस्य भवति अचः एव भवति कुतः भवति अचश्च इति परिभाषायाः उपस्थित्या ह्रस्वदीर्घप्लुतशब्दैः यत्राज कार्यं विधीयते तत्र
अचः इति षष्ठ्यन्तं पदमुपतिष्ठते इति भावः। अत्र उपधावर्णः यः वर्तते काङ्क्ष इत्यत्र सः न अच्, यः च अच् सः न उपधा, अतः अत्र ह्रस्वः न भवति इति भावः। सम्यक्। अग्रे कथयति चङि किं, चङि इत्युक्तं खलु कारयति। अत्र णिच् अस्ति, परन्तु णिचः परतः चङ् नास्ति, एवं खलु। यतोहि लट् अस्ति, चङ् तु चिलेः स्थाने भवति, स च विषयः लुङः, कारयति इति तु णिजन्तः अवश्यं, परन्तु तत्र चङ् नास्ति। अग्रे कथयति णौ किं, णौ कुतः उच्यते, णौ किं चङ्ग्युपधायाः ह्रस्व इत्युच्यमाने, एवं खलु। णौ चङ्ग्युपधायाः ह्रस्व इति नोच्येत, चङ्ग्युपधायाः ह्रस्व इत्येव यदि उच्येत कथयति अदीदपत् इत्यत्र दा धातोः ण्यन्तात् लुङि स्यङि दा इ अत् इति स्थिते आकारस्य ह्रस्वे सति पुक् न स्यात्। आकारः यः वर्तते तस्य ह्रस्वत्वे, नाम आकारस्य ह्रस्वत्वे सति तस्य आत्पन्न स्यात्, आकारान्तत्वं न लभ्येत। तस्मात् तदेव किं तत्सूत्रम्, अर्ति ह्रीलीरी क्नुयिं क्ष्मा यातां पुग्णौ इत्यनेन पुगागमः न स्यात् इति भावः। यदि तत्र णौ इत्येतस्य ग्रहणं न क्रियेत तर्हि कथयति णौ इत्युक्तौ तु आकारस्य णौ परतः उपधात्वाभावात् न ह्रस्वः इति, एवं खलु। णौ इति यदि उच्यते तदा तु आकारस्य णौ परतः, आकारः यः वर्तते तस्मात् णि परतः भवति इति कृत्वा उपधात्वाभावः, उपधायां सः आकारः न लभ्यते, सः तु अन्ते अस्ति, ह्रस्वो न भवति इति भावः। अदीदपत् इति साध्यते किल रूपं, परन्तु णिचः श्रवणं तु अत्रापि नास्ति खलु। परन्तु णौ इति अनुक्ते सति अत्र इमाः व्यवस्थाः अव्यवस्थाः जायेरन् इति अत्र उक्तम्। विस्तरेण तु अस्य रूपसिद्धिः अग्रे पठिष्यते। अदीदपत् इत्यत्र तकारात् परतः अकारः भवति, तस्य इत्त्वं भवति, तद् सद्यः एव अग्रे पठिष्यामः वयम् अचीकमत् इत्यादिषु। अतः णौ इति वक्तव्यमेव इति भावः। उपधा चङ्ग्युपधायाः ह्रस्वः इति उच्यते यदि, तर्हि पुगागमः न स्यात् इति एका आपत्तिः अनापत्तिः प्रकटिता इति। णौ इत्युक्ते उक्तौ सति तु नाम तदेव उपधा, नाम आकारः णौ परतः उपधात्वं न भजते इति कृत्वा ह्रस्वोऽपि न भवति इति भावः, एवं खलु इति उच्यते। अग्रे एतत् सम्बद्धमेव किञ्चित् कथयति। द्विर्वचनेति इति निषेधस्तु न शङ्क्यः, एवं खलु। तदेव द्वित्वनिमित्ते अचिपरे अचः आदेशः न स्यात् इति खलु उच्यते तेन। द्वित्वनिमित्त चङः उपधया व्यवहितत्वात् इति। द्वित्वनिमित्त चङ् यः वर्तते तस्य उपधया व्यवहितत्वात्, नाम उपधया तत्र व्यवधानं कृतं भवति इति भावः, एवं खलु। तर्हि अचः आदेशः नाम द्विर्वचने चेति कुतः, नाम तस्य निषेधः कुतः न शङ्क्यः, नाम अत्र एषा या पङ्क्तिः अस्ति खलु द्विर्वचने चि इति निषेधस्तु न शङ्क्यः, नाम ह्रस्वः यः प्राप्तः, पूर्वमुक्तं खलु, नाम ह्रस्वः न भवति अतः णौ इत्युक्तं, परन्तु तत्र द्वित्वनिमित्त नाम द्विर्वचने इति निषेधस्तु न शङ्क्यः, नाम द्वित्वनिमित्ते अचिपरतः निषेधः न भवति इति खलु उच्यते। तर्हि द्वित्वनिमित्तभूतः अचकः भवति, दा इत्यस्य द्वित्वनिमित्तभूतः अचकः भवति इति चेत् चङ् भवति, यतोहि चङि इत्यनेन द्वित्वं भवति, तद् अचिरेण अग्रे पठिष्यते अस्माभिः। तदेव कथयति द्वित्वनिमित्त चङ्
उपधया व्यवहितत्वात् उपधया तस्य व्यवधानम् अत्र भवति। स च उपधाभूतः वर्णः कः इ इति, नाम यः णिरूपः वर्तते इति। तत्सर्वमिदम् अग्रिमं विवरणं पठित्वा इतोपि स्फुटी भविष्यति, यदा चङि इत्यादिकं सर्वं पठिष्यते। भवतु, सद्यः अग्रे गच्छामः। कथयति तथा च प्रकृते, एवं खलु, कम् अत इति स्थितं। पूर्वं का स्थितिः आसीत्? काम् अत, एवं खलु। णौचङ्ग्योपधाया ह्रस्वः इति उपधः ह्रस्वः कृतः। काम् इत्यत्र उपधः भूतः आ इति वर्णः वर्तते, तस्य ह्रस्वः। अतः कम् अत इति स्थितिः लब्धा। अग्रे कथयति, अस्यां स्थितौ अग्रे अत्र द्वित्वम् उच्यते। द्वित्वकार्यम् अग्रे अग्रिमसूत्रद्वारा उच्यते। चङि एकमेव पदं सूत्रे भवति, सप्तमीविभक्तेः एकवचनम् इदं भवति। कथयति व्याख्याता, एकाचो द्वे प्रथमस्य इति अजादेर्द्वितीयस्य इति च अधिकृतं, नाम द्वयोः अधिकारः अत्र वर्तते। लिटि धातोरनभ्यासस्य इति सूत्रं लिटि इति वर्जम् अनुवर्तते, तदाह चङि इत्यादिना मूले सूत्रार्थः द्रष्टव्यः। चङि परे अनभ्यासधात्ववयवस्य एकाचः प्रथमस्य द्वे स्तः, अजादेस्तु द्वितीयस्य। अतः अवधानं कर्तव्यं, धातुरदि अजादिः, एवं खलु। लिटि परे अनभ्यासधात्ववयवस्य एकाचः, तस्य प्रथमस्य द्वे भवतः, अजादेस्तु द्वितीयस्य, एवं खलु। नाम चङि परे अनभ्यासधातु अवयवस्य यः एकाच्, तस्य एकाचः प्रथमस्य द्वे भवति। यदि अजादिः तत्र वर्तते, लिटि धातोः अनभ्यासस्य, लिटि धातोः एवम् अजादेर्द्वितीयस्य इति अधिकारवशात् अयम् अर्थः लभ्यते खलु। अजादेस्तु द्वितीयस्य इति। यदि धातुः अजादिः भवति तदा तदेव अनेकाच् यदि भवति तर्हि द्वितीयस्य एकाचः, तत्र द्वित्वं भवति इति भावः। इति अयं विषयः पूर्वमस्माभिः पठितः अपि वर्तते विस्तरेण। नाम अजादेर्द्वितीयस्य, एकाचो द्वे प्रथमस्य, अतः स एव अर्थः अत्रापि बोध्यः इति भावः खलु। कथयति तथा च कम् इत्यस्य द्वित्वे हलादिशेषे क कम् अत इति स्थितम्, एवं खलु। द्वित्वे सति का स्थितिः जाता? कम् कम् अत। हलादिशेषे सति का स्थितिः जाता? क कम् अत। अभ्यासस्य आदिहल् शिष्यते, अन्ये हलो लुप्यन्ते इति स्थितम्। अस्यां स्थितौ सूत्रमत्र आरभ्यते। सन्वल्लघुनि इति कथयति व्याख्याता। मूले पश्यामः, सन्वल्लघुनि चङ्परे न ग्लोपे इति, एवं खलु। तत्र सन्वत् इति एकं पदं भवति। इदम् अव्ययं भवति, वति प्रत्ययान्तम् अव्ययं। सन्वल्लघुनि खलु द्वितीयं पदं भवति। लघुनि, लघु इति शब्दस्य सप्तमीविभक्तेः एकवचनान्तम् इदं भवति। अनग्लोपे इति अपि सप्तम्यन्तं भवति। सन्वल्लघुनि नैव, चङ्परे, चङ्परे इत्यपि अस्ति खलु। चङ्परे इति सप्तम्यन्तम्, अनग्लोपे इत्यपि सप्तम्यन्तम्। तत्र चङ्परः यस्मात् सः चङ्परः, तस्मिन् चङ्परे बहुव्रीहिः भवति। अकः लोपः अग्लोपः, न अग्लोपः अनग्लोपः, तस्मिन् अनग्लोपे। सम्यक्। ततः तद् व्याख्याता कथयति अनग्लोपेति छेदः, स च कृतः एव अस्माभिः। बहुव्रीहिरिति मूले द्रष्टव्यं किं कथयति। चङ्परे इति बहुव्रीहिः, तदेव उक्तं खलु। चङ्परः यस्मात् सः बहुव्रीहिः, तदेव कथयन्नस्ति अग्रे। चङ्परो यस्मादिति विग्रह इति भावः। अग्रे कथयति कर्मधारयमाश्रित्य चङि परे इति नार्थः, एवं खलु।
कर्मधारयम् आश्रित्य चङिपरे इति नार्थः परग्रहणवैयर्थ्यात् इति। कर्मधारयमाश्रित्य अत्र चङिपरे इति अर्थः स्वीकर्तुं न शक्यते। कुतः? तथा चेत् चङि इत्येव वदेत्, चङ्परे इति कुतः वदेत्? परग्रहणस्य वैयर्थ्यं स्यात्, यतोहि परार्थः सप्तम्या एव अत्र लब्धः भवति खलु। तस्मिन्निति निर्दिष्टे पूर्वस्य इति परिभाषायाः उपस्थित्या इति भावः। सम्यक्। अग्रे कथ्यते ननु बहुव्रीह्याश्रयणे अपि अत्र लोपोऽभ्यासस्य इत्यतः अभ्यासस्य इत्यनुवृत्तौ चङ्परके लघुनि परे अभ्यासः सन्वदित्यर्थः लभ्येत। एवं खलु। इदानीम् अग्रे तत्र सूत्रार्थं ज्ञातुं ततः पूर्वम् अत्र विशेषाः केचन अस्माभिः श्रोतव्याः वर्तन्ते। तदेव अयं पक्षः सम्यक्तया अवगन्तव्यः। कथयति पुनः अवलोक्यतां। ननु बहुव्रीह्याश्रयणे अपि, नाम चङ्परे इत्यत्र बहुव्रीहिः आश्रीयते चेदपि अत्र लोपोऽभ्यासस्य इत्यतः अभ्यासस्य इत्यनुवृत्तौ अनुवर्तते। चङ्परके लघुनि परे, नाम तादृशः लघुवर्णः परतः भवेत् यस्मात् परतः चङ् भवेत्। अभ्यासः सन्वदित्यर्थः लभ्यते, नाम अभ्यासः सन्वदभावं प्राप्नोति इति अर्थः प्राप्तः भवति। कथयति तथा सति अण्यन्तेभ्यः णिश्रीदृसृभ्यः द्वित्वे अशिश्रियत् अदुद्रुवत् असुश्रुवत् इत्यत्रापि सन्वदभावः स्यात्। अण्यन्तेभ्यः इति कथयति। णिश्रीदुसृभ्यः एवं खलु। णिश्रीदुसृभ्यः चङि द्वित्वे, नाम चङि परतः द्वित्वे सति, परन्तु अण्यन्तेभ्यः इति कुतः उच्यते? अस्तु पश्यामः। यतोहि णिश्रीदुसृभ्यः नाम निश्रीदुसृभ्यः कर्तरि चङ् इति खलु पठितम्। अण्यन्तात् श्र्यादिभ्यश्च चलेः चङ् स्यात् कर्तृर्थे लुङि परे खलु। तर्हि णिश्रीदुसृभ्यः इत्यत्र णि इति ग्रहणं न कर्तव्यं वा इति भाति मम। यतो णि इति तु स्वयमेव ण्यन्तत्वं भजते खलु। अस्तु पश्यामः। अशिश्रियत् नाम तदेव श्री इत्यस्य उदाहरणं भवति। द्रु इत्यस्य अदुद्रुवत् इति उदाहरणं भवति। सृ इत्यस्य असुश्रुवत् इति भवति। असुश्रुवत् इत्यत्रापि सन्वत्वं स्यात्। सन्वदभावः यदि स्यात् तर्हि किं स्यात्? ततश्च दीर्घो लघोः इति सन्वदभावविषये अभ्यासस्य वक्ष्यमाणः दीर्घः स्यात्। अग्रे वक्ष्यते दीर्घो लघुः इति सन्वदभावविषये तत्र अभ्यासस्य दीर्घः स्यात्। तथा चेत् अशीश्रियत् अदूद्रुवत् असुश्रुवत् इत्यत्रापि सन्वदभावस्य सम्प्राप्तिः स्यात्। अतः आह अन्यपदार्थो णिरिति। अयं यः पूर्वपक्षः वर्तते इति अग्रिमद्वित्राणि सूत्राणि पठित्वा पुनः यदि पठन्ति पूर्णतया स्पष्टता अत्र भविष्यति। यतोहि तत्र सन्वदभावस्य प्रयोजनं दीर्घो लघुः इति च यत् सूत्रं वर्तते तद् एतत् संज्ञतः इति च यत् सूत्रं वर्तते एतेषां सूत्राणां पूर्वज्ञानम् अपेक्षितं भवति अस्य पूर्वपक्षस्य श्रवणाय। अतः सद्यः सकृत् श्रुतम् सम्यक् यावदवगतं तावदवगतं पूर्णतया अवगमनाय यदि सद्यः स्पष्टता न जाता तर्हि एकवारं संज्ञतः दीर्घो लघुः इत्यादीनि सर्वाणि सूत्राणि पठित्वा पुनः एतत् पठन्ति चेत् अवगमनं भविष्यति। यदि प्राक्परिचयः तेषां सूत्राणाम् अस्ति तर्हि तु एतावता अयं पक्षः भवद्भिः अवगतः स्यादपि इति अहं भावयामि। भवतु इत्यतः आह किं
नाम तत्र आक्षिप्तं खलु नाम असुस्रुवद् इत्यादिषु अपि सन्वत्वं स्यात् तेन लघु दीर्घो लघु इत्यस्य प्रवृत्तिः स्यात् अनपेक्षितः दीर्घः अशिश्रियत् अदुद्रुवत् असुस्रुवत् इत्यत्र स्यात् अशीश्रियत् अदूद्रुवत् असुस्रुवत् इत्यादीनि अनिष्टानि रूपाणि स्युः अतः आह किमाह अन्यपदार्थो णिरिति मूले उक्तम् अन्यपदार्थः णिः एवं खलु नाम अत्र कः अभिप्रायः कथयति तथा च चङ्परिणौ इति लभ्यते इति नाम तत्र सन्वल्लघुनि चङ्परे न ग्लोपे इति खलु उच्यते तत्सूत्रं प्रति णौचङ्ग्योपधाया ह्रस्वः इत्यस्मात् सूत्रात् णौ इति अनुवर्तते खलु वा न वा यतोहि सन्वल्लघुनि चङ्परे न ग्लोपे इत्यत्र तु तत्र सूत्रार्थः अग्रे वक्ष्यते नाम अङ्गसंज्ञानिमित्तं यच्चङ्परं णिरिति परन्तु एवं साप्तमिकमिदं सूत्रं वर्तते खलु सप्तमाध्यायस्य चतुर्थपादस्य 390तमं सूत्रं तर्हि प्रकृते णिः इति अर्थः कुतः लभ्यते इत्यस्ति द्रष्टव्यम् वा न वा णौचङ्ग्योपधाया ह्रस्व इति तु बहु दूरे अस्ति प्रथमं तत् सूत्रम् इदं तु 93तमं सूत्रं वर्तते अत्र अनुवृत्तिविषये किमपि पूर्वम् उक्तं वा इति द्रष्टव्यम् तत्र उक्तं खलु चङ्परो यस्मात् इति भावः कर्मधारमिति आश्रित्यादित्यादि वदन्नस्ति साक्षात् आरब्धं कृत्वा प्रकृते किं किम् अनुवर्तते इति तु द्रष्टव्यं वर्तते अङ्गस्य इति अधिकारः वर्तते अत्र लोपोऽभ्यासस्य इत्यस्मात् अभ्यासस्य इत्यनुवर्तते तत्र अन्यपदार्थः एवमेव तदेव बहुव्रीहिसामर्थ्यादेव अन्यपदार्थः अत्र णिः इति उच्यते तदेव अन्यपदार्थो णिरिति नाम तथा चङ्परे णौ इति लभ्यते नाम अन्यपदार्थत्वेन बहुव्रीहिः अस्ति खलु बहुव्रीहिः अस्ति यदि तर्हि अन्यपदार्थः कः अर्थात् विशेष्यपदं किम् अत्र इति चेत् णिः इति पदं भवति अन्यपदार्थत्वेन अत्र लभ्यते इति भावः अतः एव सूत्रार्थे तस्य प्राप्तिः भवति इति एवं खलु कथयति तथा च चङ्परेणौ इति लभ्यते नाम अयमर्थः अतएव लभ्यते इति भावः अन्यपदार्थत्वेन यदा णिः इति स्वीक्रियते तर्हि अन्यपदार्थत्वेन अत्र णिरेव स्वीकर्तव्यः इत्यत्र किं विनिगमकम् इति चेत् व्याख्यानमेव शरणम् इति चिन्तयामः सद्यः अग्रे पश्यामः व्याख्यानं च प्रसङ्गानुरोधेन भवति भवतु कथयति अशिश्रियदित्यादौ इत्यादौ च णेरभावात् नाम णिः तत्र न भवति इति कारणात् न सन्वत्वमिति भावः अशिश्रियदित्यत्र कथं णिः न भवति इति तु अनुपदमेव अग्रे प्रक्रियापठनवेलायां ज्ञास्यते कथयति न सन्वत्वमिति भावः अस्तु अग्रे कथयति स च अङ्गस्य इति अशिष्यदित्यत्र णेः अभावविषये अग्रे रहस्यं स्फुटीभविष्यति इति मया उक्तमेव आम् स च अङ्गस्य इति मूले उक्तं स च अङ्गस्य सः च अङ्गस्य च इति द्वयमप्यावर्तते इति मूले उक्तं नाम णिः इति नाम अन्यपदार्थः यः णिः इति अस्ति सः अङ्गस्य इति अधिकारः यः अत्र लब्धो भवति सः अधिकारश्च इत्येतत् आवर्तते अस्य आवर्तनं भवति इति एवं खलु ततः कथयति बहुव्रीहि
बहुव्रीहिगम्यः णिः नाम बहुव्रीहिद्वारा यः लभ्यते णिः तदेव यद्मया उक्तं तदेव व्याख्यातुः भाषया इदानीं पठन्नस्मि। बहुव्रीहिगम्यः णिः नाम बहुव्रीहिद्वारा अवगम्यते यः अत्र णिः अन्यपदार्थत्वेन लभ्यते यः णिः सः अङ्गस्य इत्यनुवृत्तञ्च अङ्गस्य इत्यनुवृत्तं तद् उभयमपि आवर्तते नाम णि णि णिः णिः अङ्गस्य इति वारद्वयमत्र तत्र तस्य आवर्तनेन लाभः भवति इति भावः प्राप्तिः भवति इति भावः कथयति। तत्र णौ इत्यावृत्तौ एकं लघुनि इत्यत्र अन्वेति एवं खलु। एकस्य णौ इत्यस्य तत्र अन्वयः लघुनि इत्यत्र वर्तते कथयति। तथा च चङ्परेणौ यल्लघु तस्मिन् परतः इति लभ्यते एवं खलु। चङ्परेणौ यः लघुः तस्मिन् परतः इति अर्थः एकः लभ्यते कथयति। द्वितीयं तु अनग्लोपे इत्यत्र अन्वयति एवं खलु। द्वितीयः यः णि इति वर्तते स अनग्लोपे इत्यत्र तस्य अन्वयः सम्बन्धः वर्तते इति अर्थः कथयति। तथा च णौ परतः यः अग्लोपः णौ परः यः अग्लोपः तस्य अभावे सति इति अर्थः लभ्यते। अनग्लोपः इति उक्तं खलु तत्र नै अस्ति अतः तस्य अभावे सति इति अर्थः लब्धः भवति कथयति। अङ्गस्य इति आवृत्तौ एकं नाम एकम् अङ्गस्य इति पदं चङ्परे इत्यत्र अन्वेति निमित्तनिमित्ताभावे षष्ठी निमित्तनिमित्तिभावे षष्ठी एवं खलु अङ्गस्य इत्यत्र। तथा च अङ्गनिमित्तभूते चङ्परके वर्णे परे इति लभ्यते कथयति। चङ्परकश्च वर्णः अर्थात् णेरिकारः एव न तु शीदृसृवाम् अन्त्यवर्णः तस्य अप्रत्ययत्वेन अङ्गसंज्ञाप्रापकत्वाभावात् इति कथयति। एतदर्थमेव अङ्गस्य इत्यस्य निमित्तषष्ठ्यन्ततामाश्रित्य चङ्परः इत्यनेन अन्वयः अभ्युपगतः तद् अन्वयविषये उच्यमानम् अस्ति अग्रे। चङ्परः इत्यतावता एव तु णौ इति न लभ्येत शीदृसृषु व्यभिचारात् इति। चङ्पर इत्येतावता एव तु णौ इति न लभ्येत णौ इति न लभ्यते एवं खलु। णि शीदृसुषु व्यभिचारात् नाम तत्र व्यभिचारः तत्र दोषः भवति इति भावः। नाम एतावता एव णौ इति न लभ्यते इति भावः। तत्र अन्यविधोऽपि यत्नः अपेक्षितः स च पूर्वमुक्तः एव कथयति। द्वितीयम् अङ्गस्य नाम द्वितीयम् अङ्गस्य इति यत् पदं वर्तते तत् नाम इत्येतत् अभ्यासस्य इति अनुवृत्तेन अन्वेति अभ्यासस्य इति अनुवर्तते खलु तेन अन्वेति। सन्वद् इति सप्तम्यन्तात् वतिः नाम सप्तम्यन्तात् वतिप्रत्ययः वर्तते इति नाम सनि इव सनि परतः यथा कार्याणि भवन्ति तद्वत् अत्रापि भवन्ति इति भावः। तदाह अङ्गसंज्ञा निमित्तमित्यादिना अथवेति। अस्तु अथवा इति पश्चात् पश्यामः। आदौ सूत्रार्थः यावान् लब्धः तत्र एकाग्रतया अवधानं कुर्मः। कः सूत्रार्थः लब्धः मूले द्रष्टव्यम्। अङ्गसंज्ञानिमित्तं यच्चङ्परं णिरिति एवं खलु। यस्मात् प्रत्ययविधिस्तदादिप्रत्ययङ्गम् इत्युच्यते खलु। अतः यस्मात् प्रत्ययः विहितः कः विहितः णिप्रत्ययः विहितः सः णिप्रत्ययः यदा परतः भवति तदा तस्मात् प्राक्तनस्य अङ्गसंज्ञा भवति खलु। अतः अङ्गसंज्ञायै कारणीभूतं भवति अङ्गसंज्ञानिमित्तं यच्चङ्परं णिरिति एवं खलु। अङ्गसंज्ञायै निमित्तं भवति चङ्परं निमित्तं यद्भवति किं तन्निमित्तं णिः इति णिरिति यावत् अङ्गसंज्ञानिमित्तं यच्चङ्परं णिरिति यावत् तत्परं लघु यत्परः
तत्परं यल्लघु तत्परं यल्लघु नाम णेः णिः परः वर्तते यस्मात् तादृशः यः लघुः सम्यक् तत्परः यः अङ्गस्य अभ्यासः एवं खलु तादृशः लघुः यदा परः वर्तते यस्मात् तादृशः यः अङ्गस्य अभ्यासः तस्य सनी इव कार्यं स्यात् सनि परतः इव कार्यं स्यात् अग्लोपे असति यदि अग्लोपः तत्र न जातः भवति तदा तदिदम् उदाहरणे समन्वयी कर्तव्यम् आम् सनी इव सन्वद्भावः कुतः उच्यमानः वर्तते तस्य फलं तु अग्रे वर्तते किं सन्यतः दीर्घो लघोः इत्यादिकम् सम्यक् इति एकः अर्थः अग्रे कथयति तत्र द्वितीयं तु अङ्गस्य इत्येतद् अभ्यासस्य अस्तु सन्वद् इति सप्तम्यन्ताद् वसिताः अस्तु अथवेति इत्यतः अथवेति व्याख्यातः अथवेति मूले उक्तं खलु अथवेति अङ्गस्य इति न वर्तते अङ्गस्य इत्यस्य आवर्तनं न क्रियते अस्मिन् व्याख्याने चङ्परे इत्येतद् अङ्गस्य इत्यत्र नान्वेति न तु लघुनि अङ्गस्य इत्यत्र अन्वेति न तु लघुनि नाम एवं रीत्या यदि व्याख्यानं क्रियते लघुनि इत्यत्र नान्वेति अङ्गस्य इत्यत्र एव अन्वेति कथयति अङ्गस्य च प्रत्ययनिमित्तत्वादेव णेः अन्यपदार्थस्य लाभः लघुनि इति तु अभ्यासस्य इत्यत्र एव अन्वेति तदाह चङ्परिणौ यदङ्गम् इत्यादिना अङ्गस्य इत्यस्य आवर्तनं यदा न क्रियते तदा एवम् अर्थः लभ्यते कः अर्थः चङ्परिणौ यदङ्गं तस्य यः अभ्यासः लघुपरः सः अभ्यासः अपि कीदृशः लघुपरः स्यात् लघुपरः तस्य इत्यादि प्रागवत् नाम तदेव सनीव कार्यं स्यात् अग्लोपे असतीत्यर्थः नाम अग्लोपः न जायमानः स्यात् अग्लोपस्य अभावे सति इत्यर्थः अतः तत्र द्विविधः सूत्रार्थः अत्र भवति अङ्गस्य इति आवर्तनेन यः सूत्रार्थः लब्धः भवति अङ्गस्य इत्यस्य अनावर्तनेन यः सूत्रार्थः लब्धः भवति अङ्गस्य आवर्तनेन सूत्रार्थः लब्धः भवति सः च पठितः एव अङ्गसंज्ञानिमित्तं यच्चङ्परम्णिः इति एवं खलु इति यावत् तत्परं यल्लघु तत्परः यः अङ्गस्य अभ्यासः तस्य सनि इव कार्यं भवति कदा णौ परतः अग्लोपे असति अग्लोपः यदा न जातः भवति तस्य अङ्गस्य इत्यस्य आवर्तनस्य अभावे चङ्परेणौ यदङ्गं तस्य यः अभ्यासः तस्य सनि इव कार्यं भवति णौ परतः अनग्लोपे सति इति द्विविधः अर्थः लभ्यते तर्हि अत्र कः अर्थः स्वीकार्यः तत्रापि काचित् चर्चा वर्तते सम्यक् बहवः विचाराः अत्र युगपदवर्तन्ते अतः ते विचाराः श्रोतव्याः मूले सूत्रार्थः यः उक्तः तस्य तु समन्वयनं वयम् अन्ततः गत्वा उदाहरणे करिष्यामः अतः तत्र आगन्तव्यं तत्रैव वर्तते परन्तु कथम् अयं सर्वोऽपि सूत्रार्थः लब्धः इत्यत्र अस्ति विशेषः ते विशेषाः यथामति अवगन्तुं श्रोतुं वा यत्नः कर्तव्यः कथयति अत्र प्रथमपक्षः एव भाष्यसम्मतः नाम अङ्गस्य इति आवर्तनेन यः सूत्रार्थः अस्माभिः लब्धः सः सूत्रार्थः एव भाष्ये तत्र अङ्गीकृतः वर्तते भाष्यसम्मतः वर्तते इति कुतः कथयति अजजगार इत्यत्र जागृधातोः जागरयति इति भवति खलु जागरयति इति णिजन्तस्य लुङि अजजगार इति भवति कथयति चङ्परेणौ यल्लघु
तदभ्यासव्यवहितम् इति न सन्वत्वम् इति भाष्योक्तेः। तदभ्यासव्यवहितत्वं भवति इति सन्वत्वं न भवति इति भाष्ये उच्यते। एवञ्च प्रथमपक्षे उन्देरण्यन्तात् चङि द्वित्वे उन्दिदि आत् इत्यत्र अभ्यासोत्तरखण्डे चङ्परेणौ लघोः अभावेन अभ्यासस्य तथाविधलघुपरकत्वविरहात् सन्वत्वाभावान्नाभ्यासदीर्घः अभ्यासदीर्घः तत्र न भवति। नाम सन्वद्भावः तत्र न भवति प्रथमपक्षं स्वीकृत्य। अन्यथा तत्र अजाजागार इति अनिष्टं रूपं भवति स्म इति भावः। कथयति द्वितीयस्य पक्षे तु चङ्परेणौ यदङ्गं नैव अयं विषयः कोच्यते उन्दिदत् इत्यत्र उच्यमानः वर्तते। रूपं तत्र किम् उन्दिदत् इति। अन्यथा तद् उन्दीदत् इति किमपि अनिष्टं रूपं भवति स्म इति भावः। अस्तु, द्वितीयपक्षे तु चङ्परेणौ यदङ्गम् उन्दिदत् इत्येतत् तदीयः अभ्यासः चङमादाय लुप्तं निमादाय वा लघुपरः इति सन्वत्वसत्वात् अभ्यासदीर्घः इति भेदः। एवं भेदः भवति। नाम उभयोः अर्थयोः ग्रहणे सति। एवञ्च प्रकृते, तर्हि प्रकृतम् आगच्छामः। यद्यपि विषयाः ये व्याख्यात्रा उक्ताः तेषां विषयाणाम् अवगमनाय अन्येषामपि धातूनां तत्र अपेक्षा भविष्यति। धातूनां परिचयस्य प्रक्रियायाः च सम्यक्तया तत्र अपेक्षा। नाम पुरतः यथा उन्दिदत् अजादागार इति अस्ति तस्याः सर्वापि प्रक्रिया पुरतः अपेक्षिता। तदा एते विचाराः भवताम् इतोपि स्फुटाः भवितुम् अर्हन्ति। ते च धातवः तत्र ण्यन्तप्रकरणेषु अनुपदमेव अग्रे पठिष्यन्ते। सद्यः प्रकृतम् आगच्छामः। ये सिद्धान्ताः एतावता श्रुताः अस्माभिः ते सिद्धान्ताः पुनः कदाचित् अस्माभिः चर्चनीयाः स्युः यदा वयं तत्तत् सिद्धान्तसम्बद्धं विचारम् अग्रे तत्तद्धातोः सन्दर्भे पठिष्यामः। तदा अधुना पुनः प्रकृतम् आगच्छामः। कथयति एवञ्च प्रकृते ककम् आत इत्यत्र व्याख्यानद्वयेपि सन्वत्वं स्थितं, सन्वतभावः भवति। पश्यामः इदानीं कम् आत इत्यवस्थायां प्रथमं सूत्रार्थमादाय आदौ सङ्गतिं कुर्मः। पश्यन्तु, कम् आत इति अस्ति खलु स्थितिः। कथयति प्रथमं सूत्रार्थं पश्यन्तु। अङ्गसंज्ञानिमित्तं यच्चङ् परं णिरिति कम् आत इत्यत्र चङ्परतः वर्तते, णिरपि अस्ति परन्तु सः लुप्तः वर्तते। केन? णिटि इत्यनेन। सम्यक्। अतः यच्चङ् परं णिरिति इति लब्धं। नाम सः तादृशे णिपरतः अङ्गसंज्ञा भवति खलु। कस्य? कम् इत्यस्य, यस्य ह्रस्वः विहितः वर्तते अस्माभिः। केन? अणुचङ्ग्योपधाय ह्रस्वः इत्यनेन। कथयति णिरिति यावत् तत्परं यल्लघु। एवं खलु। तस्मात् णेः परतः लघु अस्ति वा? कः अस्ति सः? तत्परं यल्लघु न तत्परः यस्मात् सः लघुः इति खलु उच्यते। तर्हि कम् अङ्गं किम् अस्ति अधुना? यस्य द्वित्वं विहितम् अस्ति तद् किम् अस्ति? कम् इति। एवं खलु। तर्हि कम् इति अस्ति। तत्परः यः अङ्गस्य अभ्यासः। नैव अत्र यल्लघु इति अस्ति खलु। तेन लघु इत्यनेन चङः अग्राह्यः इति। लघु अस्ति खलु सः। ततः यः अङ्गस्य अभ्यासः, अङ्गं किम् अस्ति? कम् इति अस्ति, यस्य द्वित्वं कृतमस्ति। तस्य अभ्यासः कः अस्ति? क अस्ति। कः अस्ति? क। सम्यक्।
तस्य सनि इव कार्यं नाम सन् प्रत्यये परतः यत् कार्यं तद् वक्ष्यते अग्रे किं सन्यतः सनि परतः यत् कार्यं भवति तत् कार्यं भवति कार्यं स्यात् अनग्लोपे सति। अत्र कस्यचित् अक् इत्यस्य लोपः जातः अस्ति वा न जातः अस्ति वा न वा अनग्लोपी अयं धातुः वर्तते अत्र अग्लोपः न जातः वर्तते एवं खलु इति द्वितीयः सूत्रार्थः कः चङ्परेणौ खलु अनग्लोपे सति नाम तत्र अग्लोपि अनग्लोपे इति कुतः उच्यते तस्य फलम् अपि अग्रे ज्ञास्यते अस्य निषेधः अपि वक्ष्यन्ते कस्य सन्वल्लभुनि चङ्परेण ग्लोपे इत्यस्य निषेधः अपि अग्रे वक्ष्यन्ते अस्तु द्वितीयः सूत्रार्थः कः उक्तः णौ यदङ्गं चङ्परेणौ यदङ्गं चङ्परेणौ अङ्गं किमस्ति ककम् इति अस्ति तस्य यः अभ्यासः तस्य अभ्यासः कः अस्ति क इति अस्ति पूर्वोऽभ्यासः लघुपरः तस्य यः अभ्यासः लघुपरः वा न वा तस्मात् लघुः कः अस्ति परतः अ इति अस्ति एव खलु इत्यादि प्राग्वत् इति नाम तत्र तस्य सन्वद्भावः भवति अग्लोपे सति इति भावः अग्लोपे किमुक्तम् अग्लोपे असति तदेव नाम अग्लोपः तत्र न जातः भवतु इति भावः सम्यक् इति उभयथापि अत्र सन्वद्भावः भवति इत्यर्थः ततः उक्तं खलु एवञ्च प्रकृते क कम् अत इत्यत्र व्याख्यानद्वये अपि सन्वत्वं स्थितम् सनि इव सन्वत् इति सप्तम्यन्ताद्वतिः इत्युक्तं खलु अतः सन्वद्भावः भवति एवं तर्हि यः अभ्यासः तस्य सनि इव कार्यम् इति एतावत्तु सरलतया अवगम्यते अन्यानि अपि निमित्तानि सर्वाणि स्पष्टानि एव कथयति तत्र अग्रे सूत्रमारभ्यते सूत्रं वर्तते सन्यतः इति इत्यस्ति तत्र सूत्रे द्वे पदे स्तः सनि इति एकम् अतः इति च अपरं सनि इति सप्तम्यन्तं भवति अतः इति षष्ठ्यन्तं भवति साप्तमिकमिदं सूत्रं तत्र प्रकृते व्याख्याता कथयति सनि अत इति छेदः तदस्माभिः दृष्टमेव अत्र लोपः इत्यतः अभ्यासस्य इत्यनुवर्तते अत्र लोपोऽभ्यासस्य इति भवति सूत्रं तस्मात् कथयति भ्रियां मित् इत्यस्मात् इदिति ततः इत् इत्यस्य अनुवर्तनं भवति तदाह अभ्यासस्य मूले सूत्रार्थः द्रष्टव्यः अभ्यासस्य अतः इकारः स्यात् सनि नाम अभ्यासः कः भवति इति वयं जानीमः पूर्वोऽभ्यासः तस्य यः अकारः भवति तस्य अकारस्य स्थाने इकारः भवति एवं खलु कदा यदा सन् परतः भवति तदा सम्यक् तर्हि कथयति अग्रे कीकम् अत इति स्थितम् अभ्यासः क तस्य यः अकारः तस्य अकारस्य स्थाने इत्वं भवति सर्वाणि निमित्तानि च सन्ति अत्र कीकम् अत इति स्थितिः ततः कथयति दीर्घो लघोः सूत्रमस्ति अग्रे दीर्घः इदं सूत्रं सन्वल्लघुनि चङ्परेण ग्लोपे इत्यनन्तरमेव वर्तते अतः तत्र दीर्घः इति प्रथमान्तं भवति लघोः इति तु तत्र षष्ठ्यन्तं भवति व्याख्याता कथयति अत्र लोपोऽभ्यासस्य इत्यतः अभ्यासस्य इति अनुवर्तते
तदाह अभ्यासस्य नाम सूत्रार्थम् आह अभ्यासस्य दीर्घो लघोर्दीर्घ इति मूले पश्यन्तु। अभ्यासस्य लघोः दीर्घः स्यात् सनोदभावविषये इति। यतोहि प्रकृते अभ्यासस्य लघोः दीर्घः स्यात् सन्वद्भावविषये इत्युच्यते खलु। तदेव कथयति अभ्यासावयवस्य लघोः इत्यर्थः। व्याख्याता कथयति अभ्यासावयवस्य लघोः इत्यर्थः कथयति। तत्र सन्वल्लघुनि चङ्परे इति सूत्रं सन्वच्छब्दवृत्तम् अनुवर्तते। नाम सन्वत् इति न अनुवर्तते, अन्यत् अनुवर्तते इति। ततः प्राग्वदेव द्वेधा व्याख्येयं, ततः पूर्वदेव द्विधा व्याख्या भवति इति। सनोदभावविषयः नाम तदेव सन्वल्लघुनि चङ्परे न लोपे तत्र सन्वद्भावः यः उक्तः, एवं खलु। तथा च फलितमाह सन्वद्भावविषये कथित सन्यतः इत्यत्र तपरत्वं स्पष्टार्थम् अतः इत्यत्र तपर कुतः दीर्घोकितः इति सूत्रे भाष्ये स्पष्टं स्पष्टतार्थमेव वर्तते। तस्य प्रयोजनं नास्ति, अथवा यत् प्रयोजनं पुरतः नाम साक्षात् अनुभूयते दृश्यते वा तत् प्रकारानन्तरेणापि तत्प्रयोजनसिद्धिः भवति इति भाष्ये उक्तं वर्तते। भवतु कथयति तथा च कीकम् इति च कीकम् तत्र तदेव त इत्यत्र अभ्यास इकारस्य दीर्घे अभ्यासच्युत्वे अडागमे परिनिष्ठितं रूपमाह अचीकमत् इति। एवं खलु। कुहोश्चुः इत्यनेन च्युत्वं भवति, अडागमः भवति, दीर्घो लघोः इत्यनेन तत्र सन्वद्भावः भवति। नैव अभ्यासस्य लघोः दीर्घः भवति सन्वद्भावविषये। सन्वद्भावविषयश्च तत्र दीर्घो लघोः इत्यत्र सन्वल्लघुनिचङ्परे न लोपे इत्यतः अनुवर्तते। यतोहि ततः साक्षात् समनन्तरं विद्यमानमेव इदं सूत्रं भवति। अतः सम्यक्। अतः अचीकमता इति रूपम् एतावता अत्र सिद्धं। सम्यक्। तर्हि कथमन्यानि रूपाणि? अचीकमता, अचीकमेताम्, अचीकमन्ता, एवं खलु। अचीकमथाः, अचीकमेधाम्, अचीकमध्वम्, अचीकमे, अचीकमावहि, अचीकमामहि इत्येवं रूपाणि भवन्ति। एवं खलु। इति लुङि अत्र णियाभावपक्षे रूपं विशेषः अस्ति। अपि च अयं सर्वोऽपि विशेषः अस्माभिः बुद्धौ स्थापनीयः। यतोहि अग्रे यत्र यत्र णेः प्रसङ्गः आगमिष्यति तत्र तत्र सर्वत्रापि महती अपेक्षा अस्य सर्वस्यापि प्रकरणस्य भविष्यति। अत्र अस्माभिः णिश्रीदुसृभ्यः कर्तृचङ् इत्यतः आरभ्य सर्वमेतावता अचीकमत् इत्यस्य या सिद्धिः, अचीकमता इत्यस्य सिद्धिः या पठिता तस्याः पदे पदे अग्रे अपेक्षा भविष्यति। यत्र यत्र णेः चर्चा भविष्यति, णेः उपस्थितिः भविष्यति तत्र तत्र। एवं खलु। अचीकमत् यो न जानाति अजर्घां च यः न वेत्ति। तत्र किमपि एकः श्लोकः अस्ति, कन्या तस्मै न दीयते इति किमपि। नाम पूर्वं विद्यावान् अस्ति अयं जनः इति परिशीलनाय तत्र तन्नाम यः अचीकमत इत्यस्य रूपस्य सिद्धिं कर्तुं शक्नुयात् सिद्धान्तपूर्वकम् अजर्घाः इति च एकं रूपं साधयिष्यते अग्रे ण्यन्तप्रकरणे। तस्य च सिद्धिं कर्तुं यः शक्नुयात् सः विद्याम् अधीतवान् अस्ति, विद्यावान् अस्ति इति निर्णयं कृत्वा तस्मै योग्यः वरः एषः अस्मै कन्या देया इति तत्र चाटुचणकत्वेन वदन्ति केचन। भवतु। सा कारिका मया पूर्णतया न स्मर्यते, परन्तु तथा अस्ति। भवतु। कथयति व्याख्याता
अत्र लघोरणिपरत्वं येन व्यवधानन्यायात् बोध्यम् इति। नाम दीर्घो लघोः इत्यत्र एवं खलु किमुक्तम् अभ्यासस्य लघोर्दीर्घः स्यात् सन्वद्भावविषये इत्युक्तं खलु। तर्हि सन्वद्भावविषये तु तत्र किम् उच्यते नाम अङ्गसंज्ञानिमित्तं यच्चङ् परं णिरिति यावत् तत्परं यल्लघु खलु। अतः णिपरत्वम् अत्र एव न शङ्कनीयं। नाम चकारात् परतः यः इकारः वर्तते तस्मात् परः तु कम् इत्यस्य ककारः वर्तते। तत्र येन व्यवधानन्यायेन तद्बोध्यं तद् अयञ्च न्यायः अस्माभिः पुगन्तलघुपदस्य च इति सूत्रपठनवेलायां भविता इति उदाहरणं पुरस्कृत्य चर्चितः आसीत्। येन नाव्यवधानं तेन व्यवहितेऽपि इति। नाम येन अवश्यं व्यवधानं भवति तेन व्यवहिते सत्यपि कार्याणि भवन्ति। अत्र व्यवधाने सति अभ्यासस्य लघुरेव न लभ्येत। एवं खलु। अभ्यासः यदि अपेक्षितः तर्हि निश्चयेन अभ्यासस्य उत्तरखण्डस्य तत्र व्यवधानं भवत्येव वा न वा। अपि च अन्यथा अभ्यासः एव न लभ्येत। अतः अयं विचारः पूर्वं पठितः वर्तते। भवतां यदि बुद्धौ स्यात् तर्हि अत्र अवगन्तुं क्लेशः एव न स्यात्। अग्रे कथयति णियाभावपक्षे द्वितीः मूले उक्तं खलु। णियाभावपक्षे तु कमेश्चलेश्चङ् वक्तव्यः इति वार्तिकमस्ति। कथयति आयादे आर्धातुके वा इति णिङः वैकल्पिकत्वादिति भावः। कथयति कमेश्चलेश्चङ् वक्तव्यः इति कथयति। वार्तिकं तत्र वर्तते। एवं खलु। नाम णिङ् यस्मिन् पक्षे न भवति तत्र कम् धातोः यः चिलि प्रत्ययः वर्तते तस्य चङ् वक्तव्यः। पूर्वं केन कृतः अस्माभिः चङ् णिश्रितुस्रुभ्यः कर्तरि चङ्। एवं खलु। इदानीम् अत्र णि एव नास्ति तर्हि चिलेः चङपि कुतः स्यात् अप्राप्तिः। अतः वार्तिकं वक्तुम् आपतितम्। कथयति तदेव कथयन्नस्ति अण्यन्तत्वात् अप्राप्तौ वचनम् इति उच्यते। णेरभावादिति मूले उच्यते किम् णेरभावान्न दीर्घसन्वद्भावौ। नाम प्रकृते णिः एव नास्ति अतः सन्वद्भावः अपि न भवति दीर्घोऽपि न भवति इति भावः। यतोहि तत्र किमुक्तं णेरभावान्न दीर्घसन्वद्भावौ इति। यतोहि दीर्घो लघोः इत्यनेन किमुच्यते अभ्यासस्य लघोर्दीर्घः स्यात् सन्वद्भावविषये इत्युच्यते मानवः। तत्र सन्वद्भावः कर्तव्यः केन भविष्यति सन्वल्लघुनिचङ्परेण ग्लोपे इत्यनेन भविष्यति। तदर्थं मणि परतः अपेक्षितः खलु सः अत्र नास्ति। व्याख्याता अत्र कथयति णियाभावपक्षे कमिधातोः अनुदात्तेत्वात् तङि प्रथमपुरुषैकवचने चिलेश्चङि द्वित्वे हलादिशेषे अभ्यासच्युत्वे अडागमे अचकमतेति रूपं वक्ष्यते इति रूपमग्रे वक्ष्यते। मूले दृश्यमानं च अस्ति सम्यक्। तत्र णेरभावात् दीर्घो लघुः इति अभ्यासलघुः दीर्घः न भवति। तत्र लघुनि चङ्परे अनग्लोपे इत्यनुवर्त्य चङ्परे णौ एव तद्विधानोक्तेः। एवं खलु। अतएव सन्वद्भावात् सन्न्यतः इति अभ्यासाकारस्य इत्थं च न भवति। नाम सन्न्यतः दीर्घ इति दीर्घो लघोः सन्न्यतः इति अपि न भवति। यतोहि सन्न्यतः इत्यनेन इत्यस्य प्राप्तिः भविष्यति यदा सन्वद्भावः भविष्यति। सन्वद्भावः भविष्यति यदि तत्र णि भवेत्। णि एव नास्ति वा न वा। अतः न भवति इत्यर्थः। कथं दीर्घो लघोः इति दीर्घविधौ सन्वत्वं न निमित्तं। दीर्घो इति दीर्घविधौ सन्वत्वं न निमित्तं किन्तु लघुनि चङ्परे इत्यस्य तत्र अनुवृत्त्या सन्वद्भावविषये तत्प्रवृत्तिः। अतः दीर्घसन्वद्भावौ इति पृथगुक्तिः इत्युच्यते। सम्यक्।
अतः अचकमत तर्हि कथं रूपाणि अचकमत अचकमेताम् अचकमन्त अचकमथाः अचकमेधाम् अचकमध्वम् अचकमे अचकमावहि अचकमामहि इत्येवम् अत्र रूपाणि अवगन्तव्यानि नैव नैव असङ्गतानि मया उक्तानि सम्यक् आमां सम्यगेव उक्तं यतोहि तत्र अचीकमत् इत्यादीनि णियः पक्षे अचीकमत् अचीकमेताम् अचीकमन्त अचीकमथाः अचीकमेधाम् अचीकमध्वम् अचीकमे अचीकमावहि अचीकमामहि अत्र तु अचकमत अचकमेताम् अचकमन्त अचकमथाः अचकमेधाम् अचकमध्वम् अचकमे अचकमावहि अचकामहि इत्येवं रीत्या रूपाणि भवन्ति इत्यतः अग्रिमे पाठे पठिष्यामः अद्यतनपाठः तावत् अत्रैव उपसंह्रियते मङ्गलं कुर्मः श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवञ्च भ्वादिप्रकरणस्यास्य अस्माकं क्रमे एषः षण्णवतितमः पाठः सम्पन्नतां गतः नमः सर्वेभ्यः श्रोतृभ्यः।